पूतात्मा परमात्मा च। पूतात्मा परमात्मा च मुक्तानां परमागतिः। मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। क्षेत्रज्ञोऽक्षर एव च। पूतात्मा परमात्मा च मुक्तानां परमागतिः। पूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। पूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। पूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। पूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च।